गोपिका जीवनस्मरणं नमः पार्वतीपतये जानकीकान्तस्मरणं सद्गुरुस्वामिनः पिञ्चस्तबकत्विषे तनुभृतां दारिद्र्यमुद्राद्विषे संसाराख्यतमोमुषे वरिभोः वामाङ्कसीमाजुषे सम्पादीदमुपेयुषे कलयताम् जिह्वाकुटीं जग्मुषे विश्वत्राणपुषे नमोऽस्तु सततम् तस्मै परं ज्योतिषे चन्द्रापीडाम् चतुरवदनाम् चञ्चलापाङ्गलीलाम् कुन्दस्मेराम् कुचभरनताम् कुन्तलोद्धूतभृङ्गाम् मदनशिखिनम् माम् दलम् दीपयन्तीम् कामाक्षीम् ताम् कविकुलगिरम् कल्पवल्लीमुपासे सा चन्द्रसमानकान्तिवदना नाकाधिराजस्तुता मुहुकानामपि कुर्वती सुरधुनीकाशवाग्वैभवम् श्रीकाञ्चीनगरी विहाररसिका शोकावहन्ते सताम् एका पुण्यपरम्परा पशुपतेराकारिणी राजते नारायणम् नमस्कृत्य नरम् चैव नरोत्तमम् देवीम् सरस्वतीम् व्यासम् ततो जयमुदीरयेति यम् ब्रह्मा वरुणेन्द्ररुद्रमरुतः तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यम् सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यम् योगिनः यस्यान्तम् न विदुः सुरासुरगणाः देवाय तस्मै नमः नमो धर्माय महते नमः कृष्णाय वेधसे ब्राह्मणेभ्यो नमस्कृत्य धर्मान् रक्षामि शाश्वतानि योगोशतम् कनकशृङ्गखुरम् ददाति विप्राय वेदविदुषे च बहुश्रुताय पुण्याम् च भारतकथाम् श्रूयाच्च नित्यम् तुल्यम् फलम् भवति तस्य च तस्य चैव अभ्रश्यामः पिङ्गजटाबद्धकलापः प्रांशुर्दण्डी कृष्णमृगत्वक्परिधानः साक्षाल्लोकान् पावयमानः कविमुख्यः पाराचर्यः पर्वस्वरूपम् विवृणोतु अचतुर्वदनो ब्रह्मा विबाहुरपरो हरिः अबाललोचनः शम्भुः भगवान् बादरायणः धर्मो विवर्धति युधिष्ठिरकीर्तनेन पापम् प्रणश्यति वृकोदरकीर्तनेन शत्रुर्विनश्यति धनञ्जयकीर्तनेन माद्रीसुतौ कथयताम् न भवन्ति रोगाः द्वैपायनोष्ठपुटनिःसृतमप्रमेयम् पुण्यम् पवित्रमथ पापहरम् शिवम् च
यो भारतं समधिगच्छति वाच्यमानम् इन्द्रस्य पुष्करजलैः अभिषेचनेन कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये मूकम् करोति वाचालम् पङ्गुम् लङ्घयते गिरिम् यत्कृपातमहम् वन्दे परमानन्दमाधवम् भक्तवात्सल्यजलधेः परमानन्दरूपिणः अस्मदाचार्यराजस्य प्रपन्नोऽस्मि पदाम्बुजम् त्र्यम्बकपुराधीशम् गणाधिपसमन्वितम् गजारूढमहम् वन्दे शास्तारम् कुलदैवतम् बुद्धिर्बलम् यशोधैर्यम् निर्भयत्वमरोगता अजाड्यम् वाग्पटुत्वम् च अनूपस्मरणम्